नमो नमः मित्राणि। अद्य वयं महाभाष्यानुसारेण आनुषंगिकप्रयोजनविषये चर्चयामः। अस्माभिः आदौ एव उक्तं चतुर्विधं प्रयोजनम् अत्र उपवर्णितं वर्तते। अर्थात् व्याकरणशास्त्रस्य चतुर्विधं प्रयोजनं समायाति। प्रथमं तत्र शब्दरूपब्रह्मणः उपासनया मोक्षप्राप्तिः इति प्रथमं प्रयोजनं। यतोहि कथयति शब्दे ब्रह्मणि निष्णातः परं ब्रह्माधिगच्छति। यावत् शब्दे ब्रह्मणि निष्णातः न भवति तावत् परब्रह्म इत्यस्य प्राप्तिः न भवति। अतः परमं प्रयोजनं मोक्षप्राप्तिः परब्रह्म प्राप्तिः इति वर्तते। द्वितीयं च प्रयोजनं शब्दानाम् अनुशासनम् इति भगवता भाष्यकारेण उक्तम्। अर्थात् शब्दानाम् अनुशासनम् इति द्वितीयं प्रयोजनं वर्तते। तृतीयं प्रयोजनं यस्य नाम तत्र मुख्य प्रयोजनं भवति। तानि प्रयोजनानि पञ्चविधानि वर्तन्ते। रक्षोहागम लघ्वसन्देहाः प्रयोजनम्। तदतिरिक्तम् एकम् अपरमपि त्रयोदश संख्यात्मकं प्रयोजनं भवति। अर्थात् त्रयोदश प्रयोजनानि गौणप्रयोजनानि अपि वर्तन्ते। अद्य वयं तस्यैव नाम आनुषंगिकप्रयोजनमपि भवति। आनुषंगिकप्रयोजनविषये वयं चर्चयामः। तस्यैव नाम गौणप्रयोजनमपि भवति। तेषां प्रयोजनानां संख्या त्रयोदश इति वर्तते। आदितः प्रयोजन तेषां प्रयोजनानां विषये चर्चयामः। आदौ सर्वप्रथमं तत्र प्रयोजनं वदति। भाष्यकाराः प्रयोजनं वदन्ति। ते सुराः हेलय हेलय इति कुर्वन्तः पराबभूवुः। तस्मात् ब्राह्मणेन न म्लेक्षितवै नापभाषितवै म्लेक्षा मा भूम इत्यध्येयं व्याकरणम्। अर्थात् पुराकाले यदा देवासुरसंग्रामः आसीत् तदा तत्र असुराः किं वदन्ति स्म? हे अरयः इत्यस्य स्थाने हेलयः इति वदन्ति स्म। तदा हेरयः इत्यस्य स्थाने हेलयः इति उच्चारणेन तज्जन्य दोषवशात् ते असुराः परा बभूवुः। यतोहि म्लेच्छ शब्देन दोषः जन्यते। तेन च तत्र अभीष्टकार्यस्य सिद्धिर्न भवति। अतः तस्मात् ब्राह्मणेन न म्लेक्षितवै नापभाषितवै। अतएव ब्राह्मणेन कथमपि तत्र दुष्टान् शब्दान् न तत्र प्रयुञ्ज्महि इति। अतः तस्मात् अध्येयं व्याकरणं। वयं तत्र म्लेच्छा मा भूम। यतोहि यः दुष्टशब्दस्य प्रयोगं करोति सः म्लेच्छो भवति। यथा असुराः अभवन् तो वयमपि म्लेच्छा मा भूम इत्यध्येयं व्याकरणम् इति प्रथमं प्रयोजनं भगवता भाष्यकारेण उक्तम्। द्वितीयं प्रयोजनं वदति ते सुराः। द्वितीयं प्रयोजनं दुष्टः शब्दः इति। प्रथमं प्रयोजनं ते सुराः, द्वितीयं प्रयोजनं दुष्टः शब्दः इति। तत्र प्रसङ्गः वर्तते। दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह सवागवज्रो यजमानं हिनस्ति
यथेन्द्रशत्रुः स्वरतोपराधात्। तत्र शब्दः यदि दुष्टः स्यात्, दूषितः स्यात्, केन दूषितः? शब्दे कीदृशः दोषः भवति? कीदृशः दोषः समायाति? तदा कथयति स्वरेण दोषः समायाति, कदाचित् वर्णेन दोषः समायाति। अतः दुष्टः शब्दः स्वरतः स्वरेण, स्वरतः वर्णतः वर्णेन वा स्वरतः वर्णतो वा मिथ्या प्रयुक्तो, अर्थात यदि स्वरेण दोषयुक्तः भवेत् अथवा वर्णेन दोषयुक्तः भवेत् तथा सः मिथ्या भवति, अर्थात अनर्थकः भवति। मिथ्या प्रयुक्तो अनर्थको भूत्वा किं करोति? तम अर्थम न आह। तम इत्युक्ते अभीष्टं यत् यस्य प्रयोजनस्य सिद्ध्यर्थं तद्वाक्यस्य तस्य शब्दस्य प्रयोगः क्रियते, तद् प्रयोजनस्य सिद्धिर्न भवति। तम अभीष्टम अर्थम न आह, सः शब्दः तम अभीष्टम अर्थम न आह। तदा किं करोति अग्रे? यदि अभीष्टार्थम न प्रददाति चेत न दद्यात्, कथयति नहीं अत्रैव अस्य समापनं नास्ति, अपितु स वाग्वज्रः भवति। सः वाणी स्वरूपः तत्र वज्रः भवति। तो किं करोति सः वज्रः? यजमानं हिनस्ति, यजमानस्यैव हननं करोति। तदा कथयति तादृशः शब्दः वाग्वज्रः यजमानं हिनस्ति इत्यत्र किमपि प्रमाणं वर्तते अथवा केवलम् एतत् श्रुतपरम्परा वर्तते। तदा कथयति यस्य प्रमाणमपि वर्तते, यथा इन्द्रशत्रुः यथेन्द्रशत्रुः स्वरतोपराधात्। यथा स्वरापराधेन इन्द्रशत्रुः इति मंत्रे स्वरापराधेन इन्द्रशत्रुः, तत्र इन्द्रशत्रुः हननम् अभूत्। तत्र प्रसंगः अयं वर्तते यत् इन्द्रस्य शत्रुः वृत्रासुरः आसीत्। सः कदाचित् बलवत्वं प्राप्त्यर्थम् इन्द्रस्य हननार्थं ब्राह्मणेन विजयानुष्ठानं कारितवान्। तस्मिन् विजयानुष्ठाने जपः आसीत्, मन्त्रस्य जपः आसीत्। सः मन्त्रः आसीत् इन्द्रशत्रुवर्धस्व। तत्र इन्द्रशत्रुवर्धस्व इत्यत्र अभीष्टार्थः आसीत् इन्द्रस्य शत्रुः इन्द्रशत्रुः। तो इन्द्रस्य शत्रुः इन्द्रशत्रुः अर्थात वृत्रासुरः वर्धस्व, वर्धनं प्राप्नुयात्। परन्तु तत्र इन्द्रः शत्रुः सातयिता यस्य इति कृत्वा तत्र स्वरे भेदं ब्राह्मणाः कृतवन्तः। यदि इन्द्रस्य शत्रुः इति भवेत् चेत् अत्र अन्तोदात्तत्वम् अपेक्षितम्, अन्तोदात्तत्वम् इति स्वरः भविष्यति। यदि अत्र बहुव्रीहिः भविष्यति इन्द्रः शत्रुः यस्य चेत् पूर्वपद प्रकृतिस्वरत्वं भविष्यति, आद्युदात्तत्वं भविष्यति। तो अत्र अन्तोदात्तत्वम् अपेक्षितम् आसीत्, अर्थात इन्द्रस्य शत्रुः इति षष्ठी तत्पुरुषः समासः अभीष्टः आसीत्। यदि षष्ठी तत्पुरुषः समासः अत्र अपेक्षते चेत् तत्र अन्तोदात्तत्वम् अपेक्षितम् आसीत्, परन्तु ब्राह्मणैः तत्र आद्युदात्तः कृतः। अतएव किमभूत्? सः अनुष्ठानकारयिता वृत्रासुरः स्वयमेव हनन कर्म अभूत्, अर्थात तत्र इन्द्रेण
हननं तस्य जातः इदं तत्र दुष्फलं भवति। एतादृशं दुष्फलं नागच्छेत् इत्यध्येयं व्याकरणम्। एतदर्थं व्याकरणम् अध्येयम् अवश्यं पठितव्यम् इति द्वितीयं प्रयोजनं भगवता भाष्यकारेण उक्तम्। तत्र तृतीयं प्रयोजनं कथयति यदधीतम् अविज्ञातं निगदे नैव शब्द्यते अनगनाविव शुष्कैधो न तज्ज्वलति करहिचित्। यदधीतम् अध्ययनं ज्ञानम् इति भिन्नं भिन्नं वर्तते। अध्ययनम् इत्युक्ते कंठस्थीकरणं, ज्ञानम् इत्युक्ते अवबोधः। तो यदधीतम् अध्ययनं कृतम् अविज्ञातं परन्तु तस्य बोधो न जातः, तदा किं भवति? यदधीतम् अविज्ञातं निगदेनैव शब्द्यते। तो कंठस्थीकरणं तु तत्र वारंवारम् उच्चारणेन भवति। कदाचित् पौनः पुन्येन उच्चारणं भवति चेत् कंठस्थीकरणं भवति, परन्तु अवबोधो न भवति। अवबोधः तु व्याकरणात् एव भवति। अतः यदधीतम् अभिज्ञातं निगदेनैव शब्दते। तदा एतादृशः शब्दः कीदृशः वर्तते, कीदृशः निष्फलः वर्तते? तदा कथयति अनगनाविव शुष्कैधो न तज्ज्वलति करहिचित्। अनग्नौ न अग्निः अनग्निः तस्मिन् अनगनौ। अत्र अनगनौ इत्यस्य तात्पर्यं वर्तते अर्थरूप अग्नेः अभावः। द्विविधः अग्निः वर्तते। एकः शब्दरूपः अग्निः, एकः अर्थरूपः अग्निः। तत्र यस्मिन् अग्नौ पाकक्रिया भवति, दाहकत्वं भवति, तत् अग्निः अर्थरूपः अग्निः। तत्र अ ग न इ इति आनुपूर्वी विशिष्टः यः अग्निशब्दः वर्तते सः शब्दरूपः अग्निः। तो अत्र यदि बहुशुष्कमपि तृणपुञ्ज बहुशुष्कोऽपि तृणपुञ्जसमूहः स्यात्, ऐधः स्यात्, काष्ठं स्यात्, तथापि पारे शतं, पारे सहस्रं, पारे लक्षमपि अग्निः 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 इति उच्चार्यते चेत् तत्र दाहकत्वं, तत्र ज्वलनं न भवति। यतोहि अर्थरूपी अग्निः तत्र नास्ति, अतएव तत्र ज्वलनं न भवति। तथैव यदि शब्दस्य कंठस्थीकरणं वर्तते परन्तु तस्य शब्दस्य अर्थावबोधो नास्ति चेत् सः शब्दः अनर्थको भूत्वा, यथा तत्र शुष्ककाष्ठस्य ज्वलनं शब्दः न कारयति, शब्दः न करोति, अर्थरूप अग्निः एव करोति, तथैव अयं शब्दोऽपि निरर्थकः भवति, सः अभीष्टं फलं न प्रददाति। अतएव व्याकरणम् अध्येतव्यम्, येन शब्दानां ज्ञानमपि अवबोधोऽपि स्यात्। यदधीतम् अविज्ञातं निगदेनैव शब्द्यते अनगनाविव शुष्कैधो न तज्ज्वलति करहिचित्। तो एतत् अतएव अर्थविशिष्टस्य शब्दस्य ज्ञानं स्यात्, तदर्थं व्याकरणम् अध्येयम्। चतुर्थं प्रयोजनं वदति यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र वाग्योगविद्दुष्यति चापशब्दैः। तत्र वागयोगविद् प्रयुङ्क्ते कुशलः, यः कुशलः वागयोगविद् प्रयुङ्क्ते प्रयोगं करोति शब्दान् व्यवहारकाले, व्यवहारे प्रयोगं करोति शब्दान् व्यवहारकाले, सो सः वागयोगविद् अनन्तं जयम् आप्नोति। कुत्र? परत्र, परलोके।
यतो हि एकः शब्दः सुष्ठु ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति इति भाष्यकाराः वदन्ति। अतएव तादृशः पुरुषः परत्र परलोके अनन्तं जयम् आप्नोति। दुष्यति च अपशब्दैः। द्वितीयं वर्तते दुष्यति च अपशब्दैः। तो यह कुशलः वर्तते वागयोगविद् वर्तते, सः व्यवहारकाले शब्दान् प्रयुङ्क्ते तदा अनन्तं फलं परत्र परलोके आप्नोति। परन्तु द्वितीयं यद् वाक्यं वर्तते अपशब्दैः दुष्यति, तत्र अपशब्दैः च दुष्यति। कः दुष्यति इति प्रश्नः आगच्छति। यतो हि पूर्वप्रसङ्गः वागयोगविद् इत्यस्य वर्तते। तो वागयोगविद् दुष्यति अथवा अवागयोगविद् दुष्यति इति प्रश्नः जायते। यदि कथयामः पूर्वपक्षः, अत्र पूर्वपक्षी एकः वर्तते, एकः उत्तरपक्षी वर्तते। पूर्वपक्षी कथयति यत् वागयोगविद् एव दुष्यति। तदा उत्तरपक्षी कथयति कथं, किमर्थं वागयोगविद् दुष्यति? कथयति यो हि शब्दान् जानाति अपशब्दानपि असौ जानाति। यह शब्दान् जानाति अपशब्दानपि असौ जानाति। तो एकस्यैव शब्दस्य अनेके अपभ्रंशाः भवन्ति। यथा गौः इति एकः शब्दः वर्तते, अस्य गौः इति एकस्यैव शब्दस्य नैके अपभ्रंशाः सन्ति। गावी, गोणी, गोता, गोपो, तलिका इत्यादयः। तो क्षेत्र विशेषेषु एतेषाम् अपभ्रंशानां प्रयोगः भवति। तो यः शब्दान् जानाति अपशब्दान् अपि असौ जानाति। तो किं करोति? सः शब्दप्रयोगं करोति, अपशब्दप्रयोगमपि करोति। अतएव अपशब्दैः सः दुष्यति। कः? वागयोगविद्। तदा यः उत्तरपक्षी वर्तते सः कथयति नहीं, तस्य ज्ञानं शरणं वर्तते। यदि सः जानाति, उभयविध शब्दं जानाति चेत् अपशब्दस्य प्रयोगं न करिष्यति। भवद्भिः यद् व्याख्यानं कृतं तत् विषम उपन्यासः अर्थात् विपरीतं व्याख्यानं कृतम्। अत्र दुष्यति, अपशब्दैः दुष्यति। कः दुष्यति? तो अवागयोगविद्। यतो हि यः वागयोगविद् वर्तते तस्य ज्ञानं शरणं वर्तते, सः जानाति, अतएव अपशब्दस्य प्रयोगमेव न करोति। तदा पूर्वपक्षी कथयति यत् अवागयोगविद् अयमपि न दुष्यति। कथम्? अज्ञानं तस्य शरणं। यतो हि यदि बालाः किमपि तत्र धृष्टताम् आचरन्ति तदा कश्चनपि क्रुद्धो न भवति। जानाति अयं बालः वर्तते, अबोधः वर्तते, न जानाति किं कर्तव्यं किम् अकर्तव्यम्। अतएव अज्ञानं तस्य यथा बालानां शरणम् अज्ञानं भवति तथैव अवागयोगविद् यद् वर्तते तस्यापि शरणं किं भविष्यति? तस्यापि शरणं अज्ञानं भविष्यति। तदा कथयति अज्ञानं शरणं भवितुं नार्हति। उत्तरपक्षी कथयति अज्ञानं शरणं भवितुं नार्हति। यतो हि यदि कश्चन अज्ञात्वापि ब्राह्मणं हन्यात् सुरां वा पिबेत् चेत् सः पतितः भवति। यतो हि अज्ञानं तस्य शरणं न भवति। अज्ञात्वापि पापकरणे दोषभाग् भवति। अतः दोषभाग् भविष्यति। एतदर्थम् अवागयोगविदेव यः वर्तते सः एव अपशब्दैः दुष्यति। तदा पुनः पूर्वपक्षी कथयति अयं श्लोकः कुत्रत्यः वर्तते? तदा उत्तरपक्षी वदति भ्राजानां श्लोकः। तदा कथयति यदि श्लोकः
अपि प्रमाणं भवितुम् अर्हति। यतोहि वेदवाक्यं तु नास्ति, स्मृतिवाक्यं नास्ति, एतन्नास्ति। अतः यदि श्लोकाः अपि प्रमाणभूताः वर्तन्ते चेत् अहमपि श्लोकं वदामि। उदुदुम्बरवर्णानां घटीनां मण्डलं महत् पीतं न गमयेत् स्वर्गं किं तत् क्रतुगतं नयेत्। यदि सोमरसस्य किञ्चित् पानेन, यज्ञगत सोमरसस्य किञ्चित् पानेन स्वर्गप्राप्तिः भवितुम् अर्हति चेत् उदुदुम्बरवर्णानां घटीनां यत् समुदायः वर्तते तस्य पानेन किं स्वर्गस्य प्राप्तिः न भविष्यति, अवश्यमेव नूनं भविष्यति इति पूर्वपक्षिणः आक्षेपः आसीत्। अर्थात् यथा यज्ञगत तत्र यज्ञगत सोमरसस्य पानेन, सोमरस इति तत्र मद्यपदार्थयुक्तः कदाचित् कथयन्ति जनाः, यद्यपि सोमरसस्य भिन्नं स्वरूपम् आसीत्, तथापि यदि तेन पानेन, सोमरसस्य पानेन स्वर्गप्राप्तिः भवितुम् अर्हति चेत् अहमपि पिबामि। बृहत् बृहत् तत्र घटयुक्तं, घटी इत्युक्ते तत्र घट इत्यस्य लघुस्वरूपं तत् पिबामि। तो कथं न, यदि किञ्चित् पानेन भवितुम् अर्हति स्वर्गप्राप्तिः चेत् अहं तु घटीं तत्र पिबामि, अतः अस्माकमपि स्वर्गः भविष्यति। तदा कथयति अयं प्रमत्तगीतः वर्तते भवतां, यतोहि यत् आप्तोपदेशः भवति तदेव प्रमाणं भवति, एष प्रमत्तगीतः इति कृत्वा तत्र भाष्यकाराः अत्र प्रतिपादयन्ति यत् यः अवागयोग भवेत्, वागयोग वा अवागयोगविद् भवेत्, वागयोगविद् वा भवेत्, कश्चनपि यदि अपशब्दस्य उच्चारणं करोति चेत् दोषभाग् भवत्येव इति कृत्वा अग्रे पुनः तत्र पञ्चमादि प्रयोजन विषये चर्चयामः। अद्य तावत् अत्रैव विरमामः। प्रणमामः।